ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಶ್ರೀಮತೇ ನಿಗಮಾಂತ ಮಹಾದೇಶಿಕಾಯ ನಮಃ ಶ್ರೀಮಾನ್ ವೆಂಕಟನಾಧಾರ್ಯ ಕವಿತಾರ್ಕಿಕ ಕೇಸರಿ ವೇದಾಂತಾಚಾರ್ಯ ವರ್ಯೋ ಮೇ ಸನ್ನಿಧತ್ತಾಂ ಸದಾ ಹೃದಿ. ಪೂರ್ವತನ ಭಾಗೇಶು ಮಹಾವೀರ ವೈಭವಂ ಇತಿ ಸ್ತೋತ್ರ ಕಾವ್ಯೆ ಬಾಲಕಾಂಡಾತ್ ಮುಖ್ಯಾಃ ಯೇ ಘಟ್ಟಾಃ ಸಂತಿ ತೇಷು ಕೇಚನ ದೃಷ್ಟಾಃ ತತ್ರಾದೌ रावणपीडिताः ये देवताः सन्ति तेषां वैकुण्ठगमनं भगवन्तं हरिमुद्दिश्य प्रार्थना रामावतारनिर्णयः इति एको घट्टः प्रथमः. द्वितीयस्तावत् विश्वामित्रस्य अयोध्यानगरं प्रति आगमनं यागसंरक्षणाय रामलक्ष्मणाभ्यां कृतं युद्धं तत्र ताटकतत्पुत्राणां च पराजयः इति द्वितीयो घट्टः. तृतीयस्तावत् राम लक्ष्मण विश्वामित्राः ततः परं गौतमस्य आश्रमं प्रति गच्छन्ति. तत्र अहल्यायाः शापविमोचनं सञ्जायते इति तृतीयो घट्टः. अग्रे चतुर्थः अत्यन्तमुख्यः घट्टः राम लक्ष्मण विश्वामित्राणां मिथिलानगरं प्रति गमनं शिवधनुर्भङ्गः एवञ्च तत्र सीतारामयोः विवाहः इति अत्यन्तं मुख्यः घट्टः अयम्. एनं घट्टमधिकृत्य इमानि गद्यानि विरचितानि. कुशिकसुतकथितविदितनवविधकथा मैथिलनगरसुलोचनालोचनचकोरचन्द्र खंडपरशु कोदंड प्रकांड खंडन शौंड भुजदंड चंड करकिरण मंडल बोधित पुंडरीक वनरुचि लुंटाक लोचन मोचित जनक हृदय शंकातंक परिहृत निखिल नरपति वरण जनक दुहित कुचतट विहरण समुचित करतला इति. तत्र आदिमा पंक्ति कुशिक सुतकथित विदित नव विविध कथा. अत्र कुशिक सुतः कुशिकस्य सुतः विश्वामित्रः अतैव तस्य नाम कौशिक इति. यथा दशरथस्य अपत्यं पुमान् दाशरथिर्भवति तद्वत् कुशिकस्य अपत्यं पुमान् कौशिकः. एवं कुशिकसुतः विश्वामित्रः कुशिकसुतकथित उक्तः उपवर्णितः अभिवर्णितः इति. कः अभिवर्णितः अथवा का अभिवर्णिता इत्युक्ते कथाः विश्वामित्रेण उपवर्णिताः याः कथाः सन्ति तेन उक्ताः बह्व्यः कथाः. कथाः कीदृशाः? नवविविध नव नित्यनूतन अभिनव इत्यर्थः. नूतनाः कथाः उपवर्णिताः इति स्वीकर्तुं शक्यते. अथवा नव इत्यस्य संख्यामपि स्वीकर्तुं शक्यते. नव इति संख्या इति स्वीकारे नवविधाः विविधकथाः उक्ताः इति अर्थो भवति. अथवा नूतनाः अज्ञातपूर्वाः कथाः इत्यर्थः. एवं कुशिकसुतेन उक्ताः अभिवर्णिताः अनेकाः कथाः तेन श्रुताः इत्यर्थः. तेन केन? श्रीरामेण. एवं कुशिकसुतकथितविदित ज्ञातः. केन ज्ञातः? श्रीरामेण ज्ञातः. किं ज्ञातं? कथाः ज्ञाताः. एवं कुशिकसुतकथितविदित नवविविधकथा विश्वामित्रेण उपवर्णिताः याः कथाः सन्ति तेषां सर्वेषां सङ्ग्रहणम् एकस्मिन् एव वाक्ये कृतं दृश्यते अत्र. अधुना ते त्रयोऽपि जनाः अर्थात् विश्वामित्ररामलक्ष्मणाः दण्डकारण्यादारभ्य तस्मात् दण्डकारण्यात् तेषां गमनं मिथिलानगरं प्रति अर्थात् उपसहस्र किलोमीटर् परिमितं दूरम् अतिक्रान्तव्यं. तावद्दूरं पद्भ्यां गन्तव्यम् इत्युक्तौ अत्यन्तश्रमाय कल्पते सर्वेषां. तादृशप्रवासे
राम लक्ष्मणाभ्याम श्रम परिहाराय विश्वामित्रेण उक्ताः एताः कथाः। तत्र अनेकाः कथाः उक्ताः। तत्र भगीरथस्य कथा, देवलोकात् गङ्गायाः भूलोक अवतरण वृत्तान्तः, तस्मादारभ्य कौशिकस्य अर्थात् स्वस्य कथा इति अनेकाः कथाः तत्र उक्ताः इति उक्तं वर्तते। अत्र मूले तु वाल्मीकिरामायणे कथाभिः अभिरामाभिः अभिरामौ नृपात्मजौ रमयामास धर्मात्मा कौशिको मुनिपुङ्गवः इति। अर्थस्तु अत्र स्पष्ट एव, मुनिपुङ्गवः धर्मात्मा कौशिकः रमयामास अर्थात् रामलक्ष्मणाभ्यां रञ्जनं कृतवान्। कथम् अभिरामाभिः कथाभिः इति, अभिरामाभिः कथाभिः रामलक्ष्मणाभ्यां रञ्जनं मनोरञ्जनं कृतवान् इत्यर्थः। कौ रमयामास नृपात्मजौ अर्थात् रामलक्ष्मणौ, अभिरामाभिः कथाभिः इत्यस्य गोविन्दराजये पुण्यश्लोकचरितप्रतिपादकप्रबन्धैः इत्युक्तम्। अर्थात् मनोरञ्जनम् एवमेव न कृतं वर्तते, किन्तु पुण्यश्लोकचरितप्रतिपादकप्रबन्धैः, पुण्यश्लोकाः पुण्यात्माः ये सन्ति तेषां कथाभिः इत्युक्तं वर्तते। अतः अस्माभिः यत्किञ्चित् मनोरञ्जनं क्रियते तस्य किञ्चन फलं स्यात्, तादृशफलं तदानीमेव लभ्यते यदा अस्माभिः अस्माकं पुराणानां शास्त्राणाम् अध्ययनेन यद् ज्ञानं प्राप्यते तद्द्वारा प्राप्तं फलं भवति पुण्यम्। तादृशपुण्यं यदा लभ्येत तथा मनोरञ्जनं कार्यम् इति अत्र सारः। आहत्य रामलक्ष्मणकौशिकाः एवं मिथिलानगरं प्राप्तवन्तः इति कथनस्य तात्पर्यम्। तथा ते यदा मिथिलानगरं प्राप्तवन्तः तत्र किं जातम् इति उपवर्णितमस्ति अग्रिमायां पङ्क्त्यां। गद्यमित्थं वर्तते, मैथिलनगरसुलोचनालोचनचकोरचन्द्र। मैथिलनगर मैथिल मिथिलायाः इदं मैथिलं, मैथिलः जनकः, मिथिलानगरस्य प्रभुः जनकः। मैथिलनगर मैथिलनगर इत्युक्ते जनकस्य नगरं, मिथिलानगरं जनकपुरी वा। तत्र सुलोचना, सुन्दराणि लोचनानि यासां ताः सुलोचनाः सुन्दरस्त्रियः सुन्दर्यः। मैथिलनगरे याः वसन्ति ताः सुन्दरस्त्रियः इत्यर्थः मिथिलानगरसुलोचना इत्यस्य। मिथिलानगरसुलोचनालोचना, सुलोचनानां लोचनानि अर्थात् सुन्दरीणां यानि लोचनानि सन्ति तानि चकोर, चकोर इति कश्चन पक्षिविशेषः। अयं पक्षिः साक्षात् चन्द्रप्रभां, ज्योत्स्नां चन्द्रिकां वा पिबति इति ऐतिह्यम्। अतः सुन्दरस्त्रीणां लोचनानि एव चकोरपक्षिणः इति उपमानं वर्तते। एवं मिथिलानगरसुलोचनालोचनचकोरचन्द्र इत्यस्य चकोराणां चन्द्र इव विद्यमानः अयं श्रीरामः इति। अयं रामचन्द्र खलु, अतः मैथिलनगरसुलोचनानां लोचनानि यदि चकोरपक्षिणः सन्ति तर्हि चकोरपक्षिणः यथा चन्द्रं द्रष्टुं तेषामपेक्षा भवति तद्वत् अत्रापि रघुरामस्य मिथिलानगरं प्रति आगमनवार्तां श्रुत्वा तत्रस्थाः नगरसुन्दरस्त्रियः याः सन्ति
तासां लोचनानि चकोरपक्षिणैव प्रतीक्षन्ते इति. अर्थात् अयं कश्चन सुन्दरः पुरुषः अस्पद् नगरम् आगतः. तं द्रष्टुं चकोरपक्षिणः इव सुलोचनानां लोचनानि प्रतीक्षन्ते इत्यर्थः. एकया रीत्या श्रीरामस्य रूपवर्णनं कृतं वर्तते अस्मिन् वाक्ये. भगवतः श्रीरामस्य विषये अंशत्रयम् अवश्यं ज्ञातव्यमिति. किं तत् अंशत्रयम् इत्युक्तौ श्रीरामस्य नाम राम इति नाम, तस्य रूपं दिव्यमङ्गलस्वरूपः अयं श्रीरामः, तस्य रूपं कीदृशम् इति ज्ञातव्यम्. एवञ्च तृतीयः अंशः तस्य कथा, रामायणे गाथा. अवश्यम् एतदंशत्रयं ज्ञातव्यम् अस्माभिः. तत्र रूपस्यैव वर्णनं कृतं वर्तते एकया रीत्या अस्मिन् गद्ये, मैथिलनगरसुलोचनालोचनचकोरचन्द्र इति. प्रसङ्गवशात् अन्य अंशद्वयस्यापि उल्लेखः क्रियते. तस्य कथा अर्थात् रामायणी गाथा कीदृशी, तस्य प्रशस्तिः कथं वर्तते इति ज्ञातव्यं चेत्, एवमुक्तं खलु, नास्ति गङ्गासमं तीर्थं, नास्ति मातृसमो गुरुः, नास्ति विष्णुसमो देवः, नास्ति रामायणात् परम्, नास्ति वेदसमं शास्त्रं, नास्ति शान्तिसमं सुखं, नास्ति सूर्यसमं ज्योतिः, नास्ति रामायणात् परम्, नास्ति क्षमासमं सारं, नास्ति कीर्तिसमं धनं, नास्ति ज्ञानसमो लाभो, नास्ति रामायणात् परम् इति. अतः रामायणी गाथायाः प्रशस्तिः वक्तव्यस्य अपेक्षा नास्ति, सर्वैः ज्ञायते. बहुभ्यः वर्षेभ्यः प्राक् घटिता एषा कथा अथवा वृत्तान्तम् अधुनापि अस्माभिः स्मर्यते इत्युक्ते कीदृशी कथा स्यात् इति ज्ञातुम् एतावदलम्. अवशिष्टं तावत् रामस्य नाम. रामनामस्य कीदृशं बलं भवति इत्युक्ते, तत्र उच्यते राम इति नाम्नि अक्षरशः पश्यामश्चेत् वर्णत्रयं, रकारः अकारः मकारश्चेति, सर्वं सम्भूय राम इति पदं सम्पत्स्यते. अत्र रकारः प्रत्येकं वर्णस्य काचित् अक्षरशक्तिः वर्तते इति. लोके यत्र कुत्रापि शक्तिर्भवति तादृशशक्तेः काचित् अधिदेवता अपि भवति. एवम् अर्थात् रेफस्य अधिदेवता अग्निः इत्युच्यते. तदुत्तरं यः अकारो वर्तते स च अकारः सूर्यतेजं धरति इति. अर्थात् सूर्यः एव अकारस्य अधिदेवता इति. तदुत्तरं मकारः वर्तते, मकारस्य चन्द्रः अधिदेवता इति. अग्निः, सूर्यः, चन्द्रः इत्येतासां शक्तीनां समावेशः रामशब्दे वर्तते इति. एवञ्च एतादृश्यः शक्तयः प्रत्येकं मनुष्येऽपि वर्तन्ते इति. ताः च शक्तयः वाक्, मनः, बुद्धिः अथवा दृष्टिः. वाक् इत्यस्यापि अग्निः अधिदेवता भवति. बुद्धिः, दृष्टिः इत्यनयोः सूर्यः अधिदेवता. मनः इत्यस्य चन्द्रः अधिदेवता भवति. यस्य मनुष्यस्य एतत्त्रितयमपि स्वनियन्त्रणे यदि रक्षति स मनुष्यः, तस्य शान्तिः ध्रुवा भवति. अस्यैव निरूपणं भगवता स्वयं श्रीकृष्णेन भगवद्गीतायामपि कृतं दृश्यते. पञ्चदशतमध्याये द्वादशतमश्लोकः, यदादित्यगतं तेजो जगद्भासयतेऽखिलं, यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धिमामकम् इति. मनुष्यः अभ्युदयपथि गन्तुमिच्छति चेत् विषयत्रयस्य अपेक्षा भवति. आदौ तु तस्य
पापस्य अर्थात् पूर्वजन्मनि वा अस्मिन् जन्मनि वा कृतस्य क्रियमाणस्य च पापस्य प्रक्षालनं भवेत्। पापस्य प्रक्षालनं अग्नेः भवति, अग्निः पापं दहति इति। ततः परं स मनुष्यः ज्ञानं प्राप्नुयात्। ज्ञानस्य प्राप्तिः सूर्यात् भवति, तदनन्तरमेव सः आनन्दम् अवाप्नोति इति। अर्थात् तस्य शान्तिर्वा आनन्दो वा चन्द्रेण सम्भवति इति। एवम् एतद्विषयत्रयं सर्वदा यथा स्यात् तथा रामनामं करोति इति। अर्थात् भगवद्गीतायामपि यः श्लोकः उक्तः तत्रापि अग्नेः सूर्यस्य चन्द्रस्य च शक्तेः उल्लेखः कृतः वर्तते। अतः जगति अधुनापि शक्तेः स्रोतांसि एतत् त्रयमेव आधिक्येन। अतः रामनामस्य जपः कार्यः इति अस्माकं पूर्वजैः सर्वदा उच्यते। तत्तादृशः महिमा वर्तते रामनामस्य। भवतु, इदं सर्वं प्रसङ्गवशादुक्तम्। प्रकृतमनुसरामश्चेत् मैथिलनगरसुलोचनालोचनचकोरचन्द्र इत्यनेन श्रीरामस्य रूपवैभवं कथमस्ति इति उपवर्णितमस्ति। अग्रे खण्डपरशु कोदण्डप्रकाण्डखण्डनशौण्डभुजदण्ड चण्डकरकिरणमण्डलबोधितपुण्डरीकवनरुचिलुण्टाकलोचन मोचितजनकहृदयशङ्कातङ्का परिहृतनिखिलनरपतिवरणजनकदुहितकुचतटविहरणसमुचितकरतला। इति पङ्क्तिचतुष्टयं वर्तते। प्रत्येकं पङ्क्तेः पदशः अर्थं दृष्ट्वा तस्य तात्पर्यं च परिशील्य अग्रे अस्य घट्टस्य स्वारस्यांशाः के इति चर्चिष्यामः। खण्डपरशु कोदण्डप्रकाण्डखण्डनशौण्डभुजदण्ड। अत्र शौण्डः इति शब्दः समर्थः इत्यर्थः। समर्थः भुजदण्डः यस्य सः शौण्डभुजदण्डः। कस्मिन् विषये शौण्डः? खण्ड भञ्जनम् इत्यर्थः। कं भञ्जयति? कोदण्ड, कोदण्ड प्रकाण्ड, कोदण्ड प्रकाण्ड इत्यस्य श्रेष्ठः इत्यर्थः। प्रकाण्डकोदण्ड, कोदण्ड नाम धनुः, अयञ्च धनुः श्रेष्ठः, परमश्रेष्ठः। अतः प्रकाण्ड कोदण्ड इति पदद्वयं विद्यते। एवञ्च खण्डपरशुः इति आदिमं पदं यत् वर्तते तस्य भगवतः शिवस्य इत्यर्थः। एवं शिवस्य परमोत्कृष्टः धनुषः भञ्जनं कृतवान्, तत्तादृशधनुर्भञ्जनाय योग्यभुजदण्डं यस्य वर्तते तादृशः श्रीरामः इत्यर्थः परिवस्यते। अग्रिमापङ्क्तिः चण्डकरकिरणमण्डलबोधितपुण्डरीकवनरुचिलुण्टाकलोचन। चण्डकर चिन्ततीव्रतर इत्यर्थः। किरण रश्मयः, कस्य? चण्डकररश्मयः अर्थात् उष्णकिरणाः। चण्डकरकिरणमण्डलबोधित, मण्डलं नाम बिम्बं, मण्डलबोधित, बोधित अर्थात् उत्थापित विकसित इत्यर्थः। पुण्डरीक, पुण्डरीकशब्देन अत्र पद्मं ग्राह्यम्। पद्ममित्येव न, पुण्डरीकवनम् अर्थात् पुण्डरीकानां समूह एव एकत्र वर्तते यदि पुण्डरीकवनं भवति तत्। अतः तत्तादृशवनम् इत्यर्थः। वनरुचेः, रुचिः सुन्दरता सुषमा इत्यर्थः। लुण्टाक, लुण्टाक इत्युक्ते तस्करः, चोरकरणे वा अपहर्तुं वा योग्यः। लोचन नेत्रद्वयं यस्य सः। एवमस्य अर्थः अवगन्तव्यः। अत्र यदि किञ्चन वनं वर्तते, वने बहूनि पद्मानि सन्ति, यानि पद्मानि चण्डकरकिरणमण्डलेन
బోధితాని వర్తంతే తత్తాదృశ పద్మాని వర్తంతే కుత్ర ఏకస్మిన్ వనే. తాదృశ వనం కియత్ సుందరం భవతి తత్తాదృశ సుందరతామపి లుంటాక లోచన అపహర్తుం యోగ్యాని. అర్థాత్ తత్తాదృశ సుందరతాయాః అపేక్షయాపి అస్య నయనద్వయం సుందరతాయాం అతిశేతే ఇది కథనస్య తాత్పర్యం. ఏవంచ మోచిత జనక హృదయ శంకాతంక. మోచిత విముక్త నిర్ముక్త ఇత్యర్థః. జనక హృదయ జనకస్య జనక మహారాజస్య హృదయం. జనక హృదయ శంక. శంక ఇత్యుక్తే సంశయః. మత్పుత్ర్యాః వివాహో భవతి వా, తస్యాః యోగ్యః వరః అనురూపః వరః ప్రాప్యతే వా కదాచిత్ ఇతి యా శంకా వర్తతే జనకస్య మనసి తాదృశ శంకాం దూరీకృతవాన్ ఇత్యర్థః. ఆతంకః భయః తాదృశ శంకాం భాయయతి స్మాయం శ్రీరామః. అర్థాత్ జనకస్య హృదయే శివధనుర్భంజనం అథవా శివధనోః ఉత్థాపనం ఏన కేనాపి కర్తుం శక్యతే వా, తత్తాదృశ జనః అధునా లభ్యతే వా, మత్పుత్ర్యాః వివాహః కదాచిత్ సంభవతి వా ఇది సంశయే వర్తతే జనకస్య హృదయం. తత్తాదృశ సంశయం దూరీకృత్య శివధనుర్భంగం కృత్వైవ సీతాం పరిణేతుం ఆగతః శ్రీరామః తత్తాదృశః ఇత్యర్థః. అగ్రే పరిహృత నిఖిల నరపతివరణ జనక దుహితు కుచతట విహరణ సముచిత కరతల. కరతలం నామ హస్తద్వయం. కరతల ద్వయం. పరిహృత నిఖిల. పరిహృత ఇత్యస్య వంచిత వర్జిత ఇత్యర్థః. కిం వంచితమస్తి? నిఖిల నరపతివరణ. నిఖిల సర్వేపి ఏ రాజానః తత్ర స్వయంవరే ఆగతాః సంతి తేషాం వరణ ప్రార్థనా వర్తతే. ఇమితి జనక దుహిత మత్పత్ని స్యాతితి యా ఇచ్ఛా వర్తతే తాదృశీ ఇచ్ఛా పరిహృత అధునా. అర్థాత్ వర్జిత సా ఇచ్ఛా. కేన కారణేన? శ్రీరామః ఏవ తత్ర ధనుర్భంగే సమర్థః ఇతి కారణేన తాదృశీ ఇచ్ఛా తేషాం ఫలం న లేభేతి భవతు. ఉచతట. ఉచతట సీతాయాః స్థనభాగః. తత్ర విహరణ మర్దనాది లీలార్థం విహరణ సముచిత యోగ్యః. యోగ్యః కరతల హస్తద్వయం. ఏవం పరిహృతం నిఖిల నరపతివర్ణం యయా జనకస్య దుహితుః స్థనతట క్రీడాయాః యోగ్యం కరతలం యస్య తాదృశః సుకోమల కరకమలయుక్తః ఇత్యర్థ. వస్తుతస్తు తేన కృతం కార్యం తు శివధనుర్భంగ ఏవ కృతవాన్. తత్తాదృశ కార్యం సంపాదయితుం ప్రాయశః తస్య కరతలం అత్యంత దృఢం స్యాత్. కింతు యథా తస్య కరతలం దృఢమపి వర్తతే తత్తాదృశీ కోమలతాపి వర్తతే తత్ర హస్తద్వయే శ్రీరామస్య ఇతి కథనస్య తాత్పర్యం వర్తతే. పంక్తీనాం అర్థస్తు దృష్టః. అధునా అస్య ఘట్టస్య స్వారస్యం కిమితి కించిత్ పరిశీలయామః. అత్ర కేచన అంశాః జ్ఞాతవ్యాః. ప్రథమస్తు ప్రశ్నః అయం భవతి యత్ లోకే న కోపి జనః స్వపుత్ర్యాః వివాహార్థం ఏతాదృశ నియమం అత్యంత కఠినః నియమః అయం జనసామాన్యేన ప్రాప్తుం సాధితుం అశక్యం కార్యమిదం. తాదృశ నియమః కిమర్థం స్థాపితః ఇతి ప్రశ్న స్యాత్. అస్య సంశయస్య నివారణాయ అస్మాకం పూర్వజైః ఉచ్యతే జనకః జానాతి ఏషా పుత్రీ యా మయా ప్రాప్తా సన సామాన్య కింతు అయోనిజ యతో హి సీతా జనకస్య ఔరసపుత్రీనా అపితు యజ్ఞార్థం యదా క్షేత్రస్య కర్షణం కురువంతి స్మ తదానీం ప్రాప్తా పుత్రి ఏషా. అతః ఏషా అయోనిజ అనన్యసామాన్య స్త్రీ మయా ప్రాప్తా భగవదనుగ్రహేణ ఇతి సా జానాతి స్మ. జనసామాన్యస్య
परान्वेषणे एतादृशनियमस्य अपेक्षा नास्ति। एवञ्च जनकस्य तस्य भ्रातुः अन्याः पुत्र्यः अपि सन्ति, तासां वरान्वेषणाय एतादृशनियमः न स्थापितः, अपि तु सीतायाः वरान्वेषणे एव अयं नियमः इति स्थापितः। अस्यैव प्रकल्पितस्य अस्य नियमस्य विषये कश्चन चाटुश्लोकोऽपि सुप्रसिद्धः। यः सज्जं प्रकुरुते स एव जनकजा माता, यः सज्जं न कुरुते सोऽपि जनकजा माता इति। जनकजामाता इति एकं पदं प्रथमायां पङ्क्त्यामपि अस्ति, द्वितीयायां पङ्क्त्यामपि अस्ति। को अर्थः? प्रथमवाक्ये तावत् जनकजामाता इत्यस्य जनकस्य जामाता इति विग्रहः वक्तव्यो भवति। जनकस्य जामाता, जामातां पुत्र्याः वरः, पुत्र्याः पतिः। एवं कः जनकजामाता भवितुमर्हति? यः सज्जं प्रकुरुते, सज्जं नाम धनुः। अत्र द्वितीयपादे तावत् यः सज्जं न कुरुते, न कुरुते सज्जं कर्तुम् अनर्हो भवति, अशक्यो भवति, तर्हि सः कीदृशोऽयं जनः? जनकजा माता, जनकजा माता इति पदद्वयं। जनकजा सीता, सा एव माता तस्य, जनकजा माता भवति तस्य। कस्य? यः सज्जं कर्तुं न शक्नोति, तादृशः अयं जनः जनकजा माता भवति। जनकजा सीता तस्य माता भवितुम् अर्हति इति भवतु। द्वितीयस्तावत् अत्र अयमंशः, यदा धनुर्भङ्गः जातः तदानीं श्रीरामः कथं दृष्टः? तत्रस्थजनैः, तत्र राजसभायां ये सन्ति, तेषाम् अवलोकनं, तेषां दृष्टिः कथमासीत्? श्रीरामः प्रत्येकं जनेन कथं दृष्टः इत्यस्मिन् विषये भरद्वाजरामायणे कश्चन श्लोकः प्रसिद्धः। तथा उच्यते खलु, यद्भावं तद्भवति इति। अर्थात् भगवान् सर्वदा भक्तस्य अनुरूपो भवति इति। अर्थात् यदि वयं मित्ररूपेण भगवन्तं पश्यामः, सः मित्रं भवितुमर्हति। पुत्ररूपेण यदि कश्चन भावयति, सः पुत्रोऽपि भवति। एवं यद्भावं तद्भवत्येव। अयमेव विषयः अस्मिन् श्लोके ज्ञातुं शक्यते। दोर्दण्डद्वितयेन खण्डपरशोः कोदण्डमारोपयन् कुर्वाणस्य विदेहनृपतिं तीर्णप्रतिज्ञाभरं सानन्दं कुशिकात्मजेन सुदृशां वृन्देन कौतूहलात् सव्रीडं प्रियया अवलोकितमुखा रममोऽस्तु न श्रेयसे। रामः अस्तु नः श्रेयसे, रामः अस्माकं श्रेयसे भवतु इत्यर्थः। कीदृशोऽयं रामः? अवलोकितमुखः, अवलोकितं मुखं यस्य, सः अवलोकितमुखः रामः। कथम् अवलोकितः अयं रामः? दोर्दण्डद्वितयेन खण्डपरशोः कोदण्डमारोपयन् कुर्वाणस्य, एवं कोदण्डमारोपयन् यः वर्तते खण्डपरशोः, अर्थात् पुनः शिवधनुः यत् भग्नमस्ति अधुना, तदनन्तरं कोदण्डमारोपयन् सः श्रीरामः कथं दृष्टः इत्युक्ते, विदेहनृपतिं तीर्णप्रतिज्ञाभरं, तीर्णाप्रतिज्ञा, प्रतिज्ञायाः भारः यः वर्तते सः तीर्णः, अर्थात् सम्पूर्णः इति। पूर्वमेव अस्माभिः चर्चितं, दुर्लभं कार्यं किञ्चित् सम्पादनीयम् इति यः नियमः स्थापितः, तत् तादृशप्रतिज्ञां पूरयितुं यः कश्चन मानवमात्रः प्राप्यते वा इति शङ्कां प्राप्तवान् इति जनकः। अतः अधुना तस्य तृप्तिः अस्ति जनकस्य। भवतु, कठिननियमः स्थापितश्चेदपि कश्चन वरस्तु प्राप्त एव, पुरुषोत्तम एव अयं मया यद्वररूपेण प्राप्तः इति सः तीर्णप्रतिज्ञाभरं नाम अत्र पङ्क्त्यामपि अस्माभिः पूर्वं चर्चितं, मोचितजनकहृदये शङ्कातङ्का, जनकस्य हृदये या शङ्का प्रवर्तते स्म तेन अयं जनः जनकः अधुना मोचितः इव इति। सानन्दं कुशिकात्मजेन, कुशिकात्मजः विश्वामित्रः सानन्दं पश्यति स्म,
भगवन्तं रामम्। अतः सानन्दं कुशिकात्मजेन सुदृशां बृन्देन कौतूहलात्। सुदृशाः ये सन्ति ते सर्वे कुतूहलात् तं पश्यन्ति स्म इति। कोऽयं पुरुषः कस्मादागतः, एतादृश दुर्लभं कार्यं सम्पादितवान् खलु इति कुतूहलात् कौतूहलात् पश्यन्ति स्म। सव्रीडं प्रियया, प्रियया सीतया सव्रीडं, लज्जया पश्यति स्म सा। अवलोकितमुखः एवं विविधैः जनैः विविधतया अवलोकितः जनमयं श्रीरामः इति तात्पर्यम्। एवमाहत्य विगतेषु भागेषु अस्मिन् भागे च घट्टचतुष्टयम् अस्माभिः दृष्टम् बालकाण्डात्। अग्रिमे भागे तावत् पञ्चमः घट्टः, बालकाण्डे अन्तिमश्च अयं घट्टः, परशुरामश्रीरामयोर्मध्ये यत् युद्धं घटितमासीत् तद्विषये चर्चिष्यामः। स्वस्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।